अस्मत् श्री गुरुचरणारविन्दाभ्यां नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणिकृतविधो वलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। इदानीम् अस्माकं चिन्तनावसरः बुद्धिविषये, ज्ञानविषये। अतः आत्मनिरूपणम् आसीत् खलु। तत्र आत्मनिष्ठ समवायावच्छिन्नवृत्तित्वेन बुद्धेः स्मरणम् आसीत्। बुद्धिविषये किञ्चित् तदेव बुद्धिविषये सम्यक् वक्तुमेव प्रसङ्गवशात् ग्रन्थकारः बुद्धिविषये वक्तुम् आरभते। तदा किं वदति, बुद्धिस्तु द्विविधा मता कारिकायां वर्तते। बुद्धिः द्विविधा इति, बुद्धिः स्त्रीलिङ्गः खलु, इति द्विविधा मता। अनुभूतिः स्मृतिः च। अनुभूतिः इति स्मृतिः इति। तत्र अनुभूतिः चतुर्विधा स्यात्। अनुभूतिर्चतुर्विधा। अनुभूतेः चातुर्विध्यं वर्तते। किं तत् इत्युक्ते, प्रत्यक्षमप्यनुमितिः ततोपमिति सद्दजे। प्रत्यक्षम् अनुमितिः उपमितिः सद्दजम् इत्युक्ते शाब्दम् एतद् वर्तते। एतत् सर्वमपि चतुर्विधता वर्तते अनुभूतिः। अत्रैव प्रसङ्गात् बुद्धेः कतिपयं प्रपञ्चं दर्शयति इति उक्तं। बुद्धिविषये वक्तुं प्रसङ्गवशात् आरभते ग्रन्थकारः। बुद्धिस्तु इति द्वैविध्यम् उत्पादयति, अनुभूतिः स्मृतिः च। तत्र अनुभूतिः चतुर्विधा इति। एतासां चतुस्रूणां करणानि चत्वारि। एतासां चतुस्रूणाम् इत्युक्ते प्रत्यक्ष अनुमिति उपमिति शाब्दानां चत्वारि करणानि अपि वर्तन्ते। किं तत् इत्युक्ते कानि तानि इत्युक्ते, प्रत्यक्षानुमानोपमानशब्दाः प्रमाणानि इति गौतममहर्षिणा सूत्रे उक्तं। तदेव वेदितव्यं भवति, अस्माकं ज्ञातव्यं भवति प्रत्यक्ष इति। इदानीं प्रत्यक्षविषये वक्तुम् आरभते। इन्द्रियजन्यं ज्ञानं प्रत्यक्षम् इति। इन्द्रियजन्यत्वे सति ज्ञानत्वं प्रत्यक्षम् इति प्रत्यक्षविषये। इन्द्रियजन्यत्वे सति ज्ञानत्वं प्रत्यक्षत्वम् इत्युक्ते किमर्थम् यदि केवलं ज्ञानत्वम् इति वदामः चेत्, ज्ञानत्वम् अनुमितौ अपि अस्ति, उपमितौ अपि अस्ति, शाब्दे अपि अस्ति, सर्वत्रापि वर्तते खलु। अतः तत्र अतिव्याप्तिवारणाय किम् उक्तं, केन्द्रियजन्यम् इत्युक्तं। यदि इन्द्रियजन्यं इन्द्रियजन्यम् इति पदं किमर्थम् इत्युक्ते, इन्द्रियवृत्तिरूपात् अतिवृत्तिवारणाय इन्द्रियजन्यमपि आवश्यकं भवति। तदा शङ्का किं भवति, यद्यपि मनोरूप इन्द्रियजन्यं सर्वमेव ज्ञानं खलु, मनः अपि इन्द्रियं खलु, न्यायशास्त्रानुसारेण षष्ठमः इन्द्रियः अन्तरिन्द्रियमिति उक्तं खलु अस्माभिः। तदा मनोरूप इन्द्रियस्य सर्वेषु ज्ञानेषु वर्तते एव तत्र वृत्तिः। यदा आत्मा मनसा संयुज्यते, मनः इन्द्रियैः संयुज्यते, इन्द्रियः अर्धैः विषयैः संयुज्यते, तदेव खलु ज्ञानं स्यात्। तदा उक्ते, तदा तत्रापि मनसः प्रवृत्तिः तत्र वर्तते, वृत्तिः तत्र वर्तते खलु। अतः मनोरूप इन्द्रियजन्यं सर्वमेव ज्ञानम् इति वदामः खलु। इत्युक्ते इन्द्रियजन्यज्ञानम् इत्युक्ते मनः अपि इन्द्रियं खलु, मनसः जन्यं ज्ञानं सर्वमपि प्रत्यक्षं भवितुम् अर्हति वा इत्युक्ते प्रत्यक्षमपि भवति। तदा अन्यज्ञानम् अनुमितिः अपि मनसा, उपमितिः अपि मनसा, शाब्दः अपि मनसा, सर्वेषु स्थानेषु ज्ञानेषु मनसा संयोगः वर्तते एव खलु इत्युक्ते तदर्थमेव भवति। तथापि इन्द्रियत्वेन रूपेण इन्द्रियाणां यत्र ज्ञाने करणत्वं तत् प्रत्यक्षम् इति विवक्षितं। तथापि इन्द्रियत्वेन मनसः द्वैविध्यं वर्तते। यदा मनस्थरूपेणापि वर्तते, इन्द्रियत्वरूपेणापि वर्तते। यत्र आत्मनः सुखदुःखादिविषये प्रत्यक्षस्य अनुभूति भवति खलु, तत्र मनः इन्द्रियत्वरूपेण कार्यं करोति। यदि अन्यत्र सर्वत्र तु तत्र मनस्थरूपेण एव कार्यत्वं भवति, तत्र इन्द्रियत्वरूपेण नास्ति। अतः यत्र प्रत्यक्षादिकं भवति, यदा चक्षुरादिना सन्निकर्षः भवति, चक्षुः श्रोत्रं जिह्वा रसना इति त्वचा इति सन्निकर्षः भवति, तत्र तदेव मुख्य इन्द्रियज्ञानं, तदेव मुख्यं भवति। अतः इन्द्रियार्थसन्निकर्ष उत्पन्नं ज्ञानं तथापि इन्द्रियत्वेन रूपेण यद् इन्द्रियाणां यत्र ज्ञाने करणत्वम्, इन्द्रियाणां ज्ञाने करणत्वं वर्तते। तत्र चक्षुरेव करणं,
यत्र प्रत्यक्षस्य चक्षुस्सन्निकर्षे भवति खलु तदेव एवं यत्र वर्तते तत्र मनः मनस्त्वेन वर्तते चक्षुरेव इन्द्रियेण वर्तते तत्र इन्द्रियाणां यत्र ज्ञाने इन्द्रियाणामेव करणत्वम् इत्युक्ते तत्र इन्द्रियाणामेव करणत्वं वर्तते तदेव प्रत्यक्षम् इति ग्रन्थकारेण उक्तम् आसीत् तदापि ईश्वरप्रत्यक्षं तु न लक्ष्यं कुत्र ईश्वरप्रत्यक्षे तु लक्षणं न गच्छति खलु इन्द्रियजन्यं ज्ञानं प्रत्यक्षम् इति लक्षणम् ईश्वरप्रत्यक्षे गच्छति वा ईश्वरप्रत्यक्षं नित्यप्रत्यक्षम् इन्द्रियैः गच्छति इति वक्तुं शक्यते वा इत्युक्ते ईश्वरप्रत्यक्षं न लक्ष्यम् अस्माकं लक्ष्यमेव नास्ति तत् यदि अलक्ष्ये लक्षणं न गच्छति चेत् सम्यगेव खलु लक्षणम् इति वदामः चेत् तदा किं वदन्ति इन्द्रियार्थसन्निकर्षोत्पन्नं ज्ञानं कथं भवान् एवं वक्तुं शक्यते ईश्वरप्रत्यक्षं न लक्ष्यम् इति तत्प्रत्यक्षमपि भवतु न लक्ष्यमिति कथं वदति इत्युक्ते तदा भवति न अस्माभिः न उक्तं गौतमाचार्येण गौतममहर्षिणा स्वयं सूत्रे उक्तम् आसीत् कथम् इन्द्रियार्थसन्निकर्षोत्पन्नं ज्ञानम् अव्यपदेश्यम् अव्यभिचारि व्यवसायात्मकं प्रत्यक्षम् इति सूत्रे गौतममहर्षिणा तथा उक्तत्वात् कथम् इन्द्रियार्थसन्निकर्ष उत्पन्नम् इन्द्रियैः अर्थेन सह यदा विषयैः सह यदा सन्निकर्षं भवति तेन उत्पन्नं ज्ञानं तद् किं भवति अव्यभिचारि ज्ञानं व्यभिचारी इत्युक्ते भ्रमात्मकम् अव्यभिचारी इत्युक्ते प्रमात्मकं ज्ञानं स्यात् इन्द्रियार्थसन्निकर्षेण उत्पन्नं ज्ञानं स्यात् व्यवसायात्मकं तादृशज्ञानं किं भवति व्यवसायात्मकम् इत्युक्ते सविकल्पकज्ञानम् अव्यपदेश्यम् इत्युक्ते निर्विकल्पकज्ञानं प्रत्यक्षम् इति अतः इन्द्रियार्थसन्निकर्षोत्पन्नं ज्ञानं भवेत् तत्र भ्रमात्मकं न स्यात् अव्यभिचारि ज्ञानं भवेत् तादृशज्ञानं प्रत्यक्षं भवति तत् निर्विकल्पकं सविकल्पकम् इति वर्तते इति सूत्रे गौतममहर्षिणा उक्तम् अस्ति तदेव चिन्तनीयम् अत्र अथवा ज्ञान अकरणकं ज्ञानं प्रत्यक्षं यद्यपि भवान् इच्छति ईश्वरप्रत्यक्षे जीवप्रत्यक्षे अपि लक्षणं गच्छेत् इति ज्ञान अकरणकं ज्ञानं प्रत्यक्षम् इति लक्षणं वदामः अतः अतिसुलभमस्ति खलु लक्षणं लघुभूतं खलु अतः यत्र ज्ञानम् अकरणं भवति करणकं न भवति अकरणकं भवति तादृशज्ञानं प्रत्यक्षम् इति वयं पश्यामः प्रत्यक्षस्य करणं किं प्रत्यक्षम् इन्द्रियम् अनुमितेः करणम् अनुमानम् अनुमाने व्याप्तिज्ञानं करणं तदैव उपमितेः करणम् उपमानम् उपमाने सादृश्यज्ञानं करणं भवति शाब्दे शब्दः तदेकवति पदज्ञानं करणं भवति शब्दे अपि ज्ञानं करणं भवति पदज्ञानत्वात् अतदेव उपमितो सादृश्यज्ञानमेव करणं भवति तदैव अनुमितो व्याप्तिज्ञानमेव करणं भवति किन्तु प्रत्यक्षे इन्द्रियं भवति न तु ज्ञानं भवति अतः यत्र ज्ञानम् अकरणकं करणरूपेण न वर्तते तादृशज्ञानमेव प्रत्यक्षम् एवं वदामः चेत् अस्माकं प्रत्यक्षज्ञाने जीवस्य प्रत्यक्षज्ञाने तत्र ज्ञानं करणं नास्ति इति कारणात् न अतिव्याप्ति अव्याप्ति किमपि न भवति ईश्वरप्रत्यक्षे तु कारणमेव नास्ति अतः तत्रापि लक्षणं गच्छति इति लक्षणसमन्वयः कर्तुं शक्यते अनुमितो व्याप्तिज्ञानस्य उपमितो सादृश्यज्ञानस्य शाब्दबोधे पदज्ञानस्य स्मृतिरपि स्वीक्रियते स्मृतौ अनुभवस्य अनुभवमपि ज्ञानमेव खलु अनुभवस्य तत्र करणत्वात् तत्र नातिव्याप्तिः अतः अन्यत्र अतिव्याप्तिः न स्यात् यथा अनुमितो व्याप्तिज्ञानं करणं सादृश्यज्ञाने उपमितो सादृश्यज्ञानं करणं शाब्दबोधे पदज्ञानं करणं स्मृतौ अनुभवज्ञानम् अनुभवमपि ज्ञानमेव खलु तत्करणम् अतः तत्र अतिव्याप्तिः नास्ति यतः ज्ञान अकरणकमेव स्यात् इति इदं लक्षणम् ईश्वरप्रत्यक्षसाधारणम् एतद् लक्षणम् ईश्वरप्रत्यक्षसाधारणं जीवस्यापि गच्छति यद्यपि लक्षणम् एवं वदति ग्रन्थकारः अग्रे तु जीवविषये एव जीवप्रत्यक्षविषये एव लौकिकप्रत्यक्षविषये एव वक्तुम् आरभते तदनन्तरं किं वर्तते इति पश्यामः इदानीं प्रत्यक्षानन्तरं
अनुमितिज्ञानं निरूपयति। परामर्शजन्यं ज्ञानम् अनुमितिः इति। परामर्शजन्यत्वे सति ज्ञानं यद्भवति तदनुमितिः भवति इति अस्माभिः दृष्टमेव आसीत्। परामर्शं नाम किं भवति? व्याप्तिविशिष्टहेतुमान् पक्षः खलु। धूमव्यः वह्निव्याप्य धूमवान् पर्वतः इति परामर्शं। तेन जन्यते अनुज्ञानं पर्वतः वह्निवान् इति ज्ञानं जन्यते, तदेव अनुमितिः इति उक्तं। यद्यपि परामर्शप्रत्यक्षादिकं परामर्शजन्यम् इत्युक्ते अत्र अतिव्याप्तिः खलु। परामर्शजन्यमपि भवति ज्ञानमपि भवति। किं भवति? परामर्शप्रत्यक्षादिकं। परामर्शप्रत्यक्षादिकम् इत्युक्ते धूम वह्निव्याप्य धूमवान् पर्वतः इति यदा परामर्शः भवति तदा तद्व्यवसायज्ञानं भवति। तदनन्तरम् अस्माकं किं भवति? वह्निव्याप्य धूमवान् अयं पर्वतः इति अहं जानामि इति अनुव्यवसायिकज्ञानं भवति खलु। तत्र तत् प्रत्यक्षं भवति। अनुव्यवसायं प्रत्यक्षं भवति। वह्निव्याप्य धूमवान् पर्वतः इति अनुमानेन सिद्ध्यति, परामर्शेन सिद्ध्यति। परामर्शजन्यं भवति तज्ज्ञानं, किन्तु प्रत्यक्षं भवति तदनन्तरम्। अतः परामर्शप्रत्यक्षादिकम् इत्युक्ते अनुव्यवसायज्ञानं भवति। तदपि परामर्शजन्यत्वे सति ज्ञानत्वं खलु। तत्र लक्षणस्य अतिव्याप्तिः भवति खलु इति शङ्का भवति। तथापि परामर्शजन्यं हेत्वविषयकं ज्ञानम् अनुमितिः इति लक्षणं कुर्मः। लक्षणे परिवर्तनं कुर्मः। किमिति? परामर्शजन्यं हेतु अविषयकं ज्ञानम् अनुमितिः। यत्र परामर्शजन्यत्वमपि भवेत् ज्ञानत्वमपि सिद्ध्येत् तत्र हेतुः विषयं न भवेत्। यदा अनुमितिः भवति वह्निवान् पर्वतः इति, तत्र धूमः इति हेतुः वर्तते वा? हेतुः विषयः वा? इत्युक्ते न विषयः। अतः तादृशहेतु अविषयकज्ञानमेव अनुमितिः। तदा उक्तं स्यात् भवतु, किन्तु न च कदाचित् हेतुविषयकानुमितौ अव्याप्तिः इति वाच्यं। कदाचित् सर्वेषु ज्ञानेषु एवं हेतुः विषयं भवति इति वयं न वदामः। कदाचित् वयं पर्वतसमीपे गच्छामः, अन्यदपि पर्वतं वर्तते। यदि पश्यामः चेत् एकत्र पर्वते धूमं दृश्यते, अन्यत्र न दृश्यते। तत्र द्वयोः अन्तरं भेदं वक्तुं वयं वदामः धूमवत् पर्वतः वह्निवान् इति वदामः। तत्र हेतुः अपि कदाचित् कं भवति खलु। हेतुरपि वर्तते, हेतुः अपि विषयः खलु। तादृशज्ञानेषु अयं लक्षणः कथं गच्छति इत्युक्ते तादृशज्ञानवृत्ति अनुभवत्वव्याप्य जातिमत्वस्य विवक्षितत्वात्। तादृशज्ञानवृत्ति, तादृश इत्युक्ते परामर्शजन्य ज्ञानवृत्ति अनुभवत्व व्याप्य जातिमत्वस्य तत्र विवक्षितत्वात्। एवं अनुभवत्वव्याप्य जातिमत्वम् अनुभवं वर्तते खलु। अनुभवत्वव्याप्य जातिमत्वं तत्र वर्तते इति कारणात् तत्र अव्याप्तिः न भवति। अथवा एतत् सर्वमपि बहु विस्तारमस्ति, गुरुभूतमस्ति, अथवा लघुभूतं ज्ञानं वक्तव्यं चेत् वयं वदामः कदा? अथवा व्याप्तिज्ञानकरणकं ज्ञानम् अनुमितिः। यज्ञानं यस्मिन् ज्ञाने व्याप्तिज्ञानं करणं भवति, करणकं भवति, तादृशज्ञानम् अनुमितिः। व्याप्तिज्ञानं कुत्र करणं भवति, करणकं भवति इत्युक्ते केवलम् अनुमितौ एव भवति। प्रत्यक्षे व्याप्तिज्ञानं नास्ति, उपमितौ व्याप्तिज्ञानं नास्ति, शाब्दबोधे व्याप्तिज्ञानं नास्ति। अतः व्याप्तिज्ञानकरणकं ज्ञानम् अनुमितिः लक्षणं सम्यक् वर्तते। एवमेव तदा अन्यदपि वर्तते सादृश्यज्ञानकरणकं ज्ञानम् उपमितिः। उपमितिः इत्युक्ते सादृश्यज्ञानं यत्र करणकं वर्तते तदेव ज्ञानम् उपमितिः। तदेव पदज्ञानकरणकं ज्ञानं शाब्दबोधः। यत्र पदज्ञानं करणं भवति तादृशज्ञानं शाब्दबोधः। वस्तुतस्तु यदि वस्तुतः पश्यामः चेत् यां काञ्चित् अनुमितिव्यक्तिम् आदाय पर्वतः वह्निवान् इति अनुमितिव्यक्तिम् आदाय तद्व्यक्तिवृत्ति तादृशव्यक्तिवृत्ति तदनुमितिव्यक्तिवृत्ति परामर्शजन्यवृत्ति तत्र वर्तेते। प्रत्यक्ष आवृत्तिजातिमत्वं प्रत्यक्षे न वर्तेते। प्रत्यक्षे आवृत्तिः स्यात्, तद्व्यक्तिवृत्तिः स्यात्, प्रत्यक्षे आवृत्तिः च स्यात्। तादृशजातिमत्वम् अनुमितित्वम्। एवं यत्किञ्चित् यदि अनुमितेः लक्षणम् अनुमितित्वम् इति उक्तं, तदेव प्रत्यक्षत्वमपि वक्तुं शक्यते। एवं यत्किञ्चित् प्रत्यक्षादिकम् आदाय
यत्किञ्चिदपि प्रत्यक्षं भवति चेत् तत् स्वीकृत्य तद्व्यक्ति वृत्ति अनुमितिवृत्ति अवृत्तिजातिमत्वं तत्र अनुमितिवृत्ति न जात अनुमिति अवृत्तिजातिमत्वं स्यात् तादृश वृत्तिजातिमत्वं प्रत्यक्षत्वादिकम् इति अपि वक्तुं शक्यते इति ग्रन्थकारेण उक्तं। धन्यवादाः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। श्रीगुरुभ्यो नमो नमः।